श्री पुण्यलिंगेश्वर स्वामिने नमः। ओम श्री पुण्यलिंगेश्वर स्वामिने नमः। श्रीगुरुभ्यो नमः। हरिः ओं। सहस्रशीर्षा सहस्रपादस्सभं विश्वतोहरत्वाम् अत्यधिष्ठदिहाङ्गुलं पुरुषे वेदकं दर्भं यद्भूतं यच्चभव्यं तामृतत्वशेषानः यदन्नेनाद्रुहदेतावानस्य महिमतज्याया गुष्यपूर्यवादोस्य विश्वभूतानि त्रिपादस्यामृतं द्वित्रिपादोर्द्वपदेत् पुरुषः पादोस्य भवात् पुनः ततो विश्वङ्ग्रामतु सायनानजनेयविदस्माद्विराडजायताम् विराजो अधिपुरुषः जातो अद्यरुच्यता पश्चाद्भूमिमदपुरः यत्पुरुषेण विषादेवा यज्ञमदन्मदवहन्तस्यासीधाज्यं ह्रीष्मयुद्मशरद्भिः सप्तास्यासन्वरदयः त्रिशब्दः समिदकृतः देवा यद्यज्ञं तन्मानाः अबध्नं पुरुषं भजं तं यज्ञं वरेः च प्रोक्षन्न पुरुषं जातमकृतः तेन देवायन्ता साध्या ऋषे चेदस्माद्यज्ञसर्वहुतः ऋषस्सामारिजिङ्गिरिचन्दाकुंशजिङ्गिरे तस्मादस्माज्जाता अजावयत्पुरुषं विदतुः गदिता विकल्पयन्नमकं किमस्य गो बाहु काबूरूपादवच्चेत् ब्राह्मणोऽस्यामकमासीत् बाहुराजन्यकृतः ऊरुदस्य द्वैजवद्व्यागं शूद्रो जायते चन्द्रमा मनसो जातः चक्षुः सूर्यो जायतमकादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोद्यो समवर्ततपभ्यां भूमिर्दिशस्त्रोत्रात् तदा लोकागमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तपारिगर्भानि रूपाणि विजित्य धीरः नामानि कृत्वा विवदन्यदास्ति दाता पुरस्ताद्यमुदाजहारां शक्रप्रविद्वां प्रतिशच्चतस्त्रात् त्वमेवं विद्वानमृतेः भवति नान्यपन्थायनाय विद्यते। ओम श्री पुण्यलिंगेश्वर स्वामिने नमः। ओम श्री पुण्यलिंगेश्वर स्वामिने नमः। श्रीगुरुभ्यो नमः। हरिः ओं। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापाम् आयतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति। श्रीगुरुभ्यो नमः। हरिः ओं। गुरुर्ब्रह्मा महेश्वरो साक्षात् ब्रह्म तस्मै श्रीगुरवे नमः। देवी वाचमन्त्रदेवासां स्वरूपाहारजबन्धिशानमन्त्रे यमजं दानते निर्भागस्मां नोपसुष्टते मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां एकरत्नानुकूल्यतां फलसिद्धिरस्तु स्त्रीतमर्दतमानन्दगन्धरं सर्वदेवतं जीवं लोकर्तारं विश्वाकरमानवयं प्रागादिनमुत्पन्नसानगाद्य महर्षयः पंचवेदरोक्तारः स्मर्तव्यास्ते निरन्तरं श्रीमदाधिक्यमन ब्रह्मस्वरूपाभ्य उमामहेश्वराभ्य नमः लक्ष्मीनारायणाभ्य नमः वाणीहृदर्भ्य नमः जयमृतनाभ्य नमः संज्ञाभास्कराभ्य नमः वातापितृभ्याय नमः अग्ने नमः सर्वेभ्यो महाजनेभ्यो महादेवताभ्यो नमो नमः। जम्यास्तं वृक्षालयामि नेत्राजम्यहं चक्रमणेश्वसनाथनाय जगन्मयाय स्वाहा हस्तं वृक्षालयामि ब्रह्मणे नमः शतनमः नमः सुनाशेराय नमः विगर्दनाय नमः परमेश्वराय नमः जनार्दनाय नमः वामदेवाय नमः भगवते नमः सवित्रे नमः लोकेशाय नमः सदाशिवाय नमः शङ्कराय नमः जिष्णवे नमः पुष्णवे नमः प्रजापते नमः विष्णवे नमः शिवाय नमः वास्तवस्पते नमः कर्मदाक्षिणे नमः स्वयंभुश्री विराटविश्वकर्मा परब्रह्मणे नमो नमः उत्तिष्ठन्तु भूतविजाताः यदि मुबारकाय तेजामृतेन ब्रह्मकर्ममारप्रणस्य परब्रह्महरपरमदेवते दैविकैत्रियन्दः प्राणायामेन योगः ओं भूः ओं भुवः सोगं शिवः ओं आवञ्जनः ओं तपः ओं सत्यमन्तस्य दुर्वरण्यं भर्गवदेवस्य धीमहि धियो यो न प्रचोदयात् मापचतरसम्प्रतं ब्रह्मपौरवसुनवाचं प्रत्यमङ्गलविशेषणविशिष्टायां शुभदितौ श्रीमानिर्पथगद्रपस्य अम्मानन अनाथलासमगद्रपस्य नामधेय पाण्डुलगद्रपस्य कट्टिशङ्करनामदेश्य सद्रमधेमदेश्य परमेश्वरनाम्निं श्रावणीनाम्निं पुत्रपुत्रहन्तस्नामदेश्यां सञ्जनानाम्निं चन्द्रामदेश्य मातृमतस्थाने रामनामदेशमुत्तमानाम्निं सह कुटुम्बानां तदहजर्वेगोत्राणां सर्वे भक्तीनां क्षमस्तेरे धैर्या वीर्यव्ययारोग्यन्द्रमार्दकामोक्षाच्युतृपिता फलपुरुषाद महापुण्यलिंगेश्वर स्वामी संपूर्ण अनुग्रहग्रणागराक्षवीक्षणप्रसादसिद्धिरस्तु। गणानान्त्वा गणपतिं हवामहेकं गवीनाम् उपमस्त्रवसंज्येष्ठराजं ब्रह्मणां ब्रह्मस्वानशरणवन्नोऽधिपस्थिताः गणाधिदेवताभ्यो नमो नमः। पुण्यलिंगेश्वर स्वामी देवताभ्यो नमो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि हासनं समर्पयामि हस्ते अर्घ्यं समर्पयामि
पादयोपाद्यं समर्पयामि सुवर्णनवरत्नखचितः सिंहासनं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि ओम अवश्यमयोगवादान भोजदात्र महेरणिकवसमोरधः तस्य भाजयितनः विदुर्मत्रः समारङ्गमामभाय शक्य आयजन्मदापजनयताजनहैति शुद्धोदकस्नानं समर्पयामि स्नानान्तरे वस्त्रैकं समर्पयामि यज्ञोपवीतं धारयामि श्रीगन्धं धारयामि गन्धस्योपरि अलङ्करणार्थम् अक्षतानि समर्पयामि पुष्पे पूजयामि ओम शिवाय नमः ओम महेश्वराय नमः ओम शम्भवे नमः ओम पिनाकिने नमः ओम शिशुशेखराय नमः ओम कालकालाय नमः ओम विरूपाक्षाय नमः ओम नीलकण्ठाय नमः ओम मृत्युञ्जयाय नमः सर्वेश्वराय नमः श्रीपुण्यलिङ्गेश्वर स्वामी देवताभ्यो नमो नमः पुष्पाणि समर्पयामि धूपम् वनस्पतिर्भवेर्नानागन्धे सुसंयुतः घंटानादं शिवार्पणं धूपमाग्रापयामि घंटानादं श्रावयामि साक्षादेवं दर्शयामि अदा नैवेद्याय च ओं भूर्भुवस्वः ओं तत्सवितुर्वरेण्यं देवस्थितिमहिर्योजन प्रचोदयात् श्रीपुण्यलिङ्गेश्वर स्वामी देवताभ्यो नमो नमः इति महानैवेद्यानि समर्पयामि ओं प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा मुदानाय समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानमसिपुत्र भोजनं समर्पयामि हस्तं प्रक्षालयामि पादं प्रक्षालयामि मुखे शुद्धाचमनीयं समर्पयामि नागवल्लीदलैर्युतं मुक्ताचरणमक्तं ताम्बूलं प्रतिहृतां ताम्बूल हृदयक्षतानि समर्पयामि यदा मङ्गलनीराजनं कृत्वा येकरार्धस्करं श्रीपुण्यलिङ्गेश्वर स्वामी देवताभ्यो नमो नमः आनन्दकर्पूरदिव्यमङ्गलनीराजनं दर्शयामि पार्वतीपतये हर हर महादेव शम्भो शङ्कर नमः शिवार्पणमस्तु दातादातॄणां भुवनस्य स्फुरदेवं सुधारभवाद्याम् इममज्ञप्सुनभा बृहस्पतिदेवपादो जमानं यद्यादयानि कानि पामानि जन्मान्तर्कृतानि चितानि तानि प्रणिष्यन्ते प्रदक्षिणपदे पदवापो अहं पापकर्म अहं पाप आत्मा भावसम्भवः त्रायमान् कृपया देव शरणागतचल अन्यदा शरणं नास्ति त्वमेव शरणं मम स्मरणकार्यभावेन रक्ष रक्ष पुण्यलिङ्गेश्वर स्वामी देवताभ्यो नमो नमः ध्यानपूर्वकाविदात्मक सुवर्ण दिव्य मंत्र पुष्पसहित आत्मप्रदक्षिण नमस्कारान् समर्पयामि यस्य स्मृत्यादिनामोपचारपूजागृहादिषु न्यूनं संवर्धं याते सद्यो वन्दे गणादिमन्त्रहीनं क्रियाहीनं भक्तिहीनं गणादिपूजितं मया देव परिपूर्णं दास्यामि अध्ययनाह्वानादि षोडशोपचार पूजया च भगवान् सर्वोत्तम अशुप्रतापराधभूत्वा सुप्रसन्ना उत्तरेशवकर्मण विघ्नमस्व देवबन्धो ब्रुवन्तु प्रसादं शिरगा गृह्णामि ॐ श्री पुण्यलिङ्गेश्वर स्वामिने नमः ॐ श्री पुण्यलिङ्गेश्वर स्वामिने नमः ॐ श्री पुण्यलिङ्गेश्वर स्वामिने नमः।